महागणपतये नमः। ऋतं वच्मि सत्यं वच्मि स्वाहा। महागणपतये नमः। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानूजानम् अवशिष्यम् अवपुरस्तात् अवदक्षिणात्तात् अवपश्चात्तात् अवोत्तरात्तात् अवजोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् स्वाहा। महागणपतये नमः। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वैतोऽसि त्वं प्रत्यक्षं ब्रह्मासि सज्ञानमयो विज्ञानमयोऽसि स्वाहा। महागणपतये नमः। सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तत्त्वस्तिष्ठते सर्वं जगदिदं त्वयमेष्यते सर्वं जगदिदं त्वयप्रत्येते त्वं भूमिरापो नलो निलो नभः पञ्चत्वारि वा आत्मदानि स्वाहा। महागणपतये नमः। त्वं